ॐ ग्लौं गं गणपते नमः श्रीगुरुभ्यो नमः श्री, श्री हेरम् वस्तुति नरनारायणकृतं नमस्ते गणनाथाय भक्तसंरक्षकाय ते भक्तेभ्यो भक्तिदात्रे वै हेरम्बाय नमो नमः अनाधानां विशेषेण नाधाय गजवक्त्रिणे चतुर्बाहुधरायैव लम्बोदरनमोऽस्तु ते ढुण्डये सर्वसाराय नानाभेदप्रचारिणे भेदहीनाय देवाय नमश्चिन्तामणे नमः सिद्धिबुद्धिपते तुभ्यं सिद्धिबुद्धिस्वरूपिणे योगाय योगनाथाय शूर्पकर्णाय ते नमः सगुणाय नमस्तुभ्यं निर्गुणाय परात्मने सर्वपूज्याय सर्वाय देवदेवाय ते नमः ब्रह्मणां ब्रह्मणे तुभ्यं सदा शान्तिप्रदायका सुखशान्तिधरायैव नाभिशेषाय ते नमः पूर्णाय पूर्णनाथाय पूर्णानन्दाय ते नमः योगमाया खेलकाय नमो नमः अनादये नमस्तुभ्यमादिमध्यान्तमूर्तये सृष्टिपात्रे पात्रे च संहर्त्रे सिंहवाहाय ते नमः गताभिमानिनां नाधस्त्वमेवात्र न संशयः तेन हेरम्बनामासि विनायकनमोऽस्तु ते किं स्तुवस्त्वां योगाभेदमयं परम् अतस्त्वां प्रणमावो वैतेन तुष्टो भव प्रभो एवमुक्त्वा नतौ तत्र नरनारायणावृषी तावुत्थाप्य गणेशाना उवाच घननिस्वरः हे रम्भ उवाच वरं चित्तेप्सितं दास्यामि भ्रूतं भक्तियन्त्रितः महाभागावादिमुनि योगमार्गप्रकाशकौ भवत्कृतमिदं स्तोत्रं मम प्रीतिकरं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदं तथा यद्यदिच्छति तत्तत्त्वयि दास्यामि स्तोत्रपाठतः मम भक्तिप्रदं चैव भविष्यति सुसिद्धिदम् इति श्रीमन्मुत्कले महापुराणे तृतीये खण्डे नरनारायणकृता श्री हेरम्बस्तुतिः